Parana Do Ek Do परमात्मने नमः भक्ति योगा द्वादश अध्यायः सति ये सपक्षर अव्यक्तम् ते सांख्ये युगमित्तमः श्री भगवान् वाच मय्या अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धर्ता मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मय्या वेशिदशेकसम् मय्युव मन आधत्स सत्यं धनञ्जय
I said, so video to like and subscribe it.